श्रीगणपतिस्तोत्रम् सुवर्णवर्णसुन्दरं सितैकदन्तबन्धुरं गृहीतपाशकाङ्कुशं वरप्रदाभयप्रदं चतुर्भुजं त्रिलोचनं भुजङ्गमोपवीनितं प्रफुल्लवारिजासनं भजामि सिन्धुराननं किरीटहारकुण्डलं प्रदीप्तबाहुभूषणं प्रचण्डरत्नकङ्कणं प्रशोभिताङ्घ्रियष्टिकं प्रभातसूर्यसुन्दराम्बरद्वयप्रधारिणं सरलहेमनूपुरं प्रशोभिताङ्घ्रिपङ्कजं सुवर्णदण्डमण्डित प्रचण्डचारुचामरं गृहप्रतीर्णसुन्दरं युगक्षणं प्रमोदितं कवीन्द्रचित्तरञ्जकं महाविपत्तिभञ्जकं षडक्षरस्वरूपिणं भजेद् गजेन्द्ररूपिणं विरिञ्चि विष्णुवन्दितं विरूपलोचनस्तुतिं गिरीशदर्शनेच्छया समर्पितं पराशया निरन्तरं सुरासुरः सुपुत्रवामलोचनः महामखेष्टमिष्टकर्मसु भजामि तुन्दिलं मदोघलुब्धचञ्चलार्कमञ्जुगुञ्जितारवं प्रबुद्धचित्तरञ्जकं प्रमोदकर्णचालकम् अनन्यभक्तिमानवं प्रचण्डमुक्तिदायकं नमामि नित्यमादरेण वक्रतुण्डनायकं दारिद्र्यविद्रावणमाशुकामदं स्तोत्रं पठेदेतदजस्रमादरात् पुत्रे कलत्रस्वजनेषु मैत्री पुमान्मवेदेकवरप्रसादात्। श्रीवरदगणेशकवचं श्रीभैरव उवाच महादेवी गणेशस्य वरदस्य महात्मनः कवचं ते प्रवक्ष्यामि वज्रपञ्जरकाभिधम्। ॐ अस्य श्रीमहागणपतिवज्रपञ्जरकवचस्य श्रीभैरवऋषिः गायत्र्यं छन्दः श्रीमहागणपतिर्देवता गङ्बीजं ह्रीं शक्तिः कुरु कुरु कीलकं वज्रविद्यासिद्ध्यर्थे महागणपतिवज्रपञ्जरकवचपाठे विनियोगः। विघ्नेशं विश्ववन्द्यं सुविपुलयशसं लोकरक्षाप्रदक्षं साक्षात् सर्वापदासु प्रशमनसुमतिं पार्वती प्राणसूनुं प्रायः सर्वासुरेन्द्रैः ससुरमुनिगणैः साधकैः पूज्यमानं कारुण्येनान्तरायामितमभशमनं विघ्नराजं नमामि। ॐ श्रीं ह्रीं गं शिरः पातु महागणपतिः प्रभुः विनायको ललाटं मे विघ्नराजो भ्रुवौ मम पातु नेत्रे गणाध्यक्षो नासिकां मे गजाननः श्रुतिमेव तु हेरम्बो गण्डो मोदकशासनः द्वे मातरो मुखं पातु चाधरो पात्वरिन्दनं दन्तान् ममैकदन्तो व्याद्वक्रतुण्डो वताद्रसां गाङ्गेयो मे गलं पातु स्कन्धौ सिंहासनोऽवतु विघ्नान्तको भुजौ पातु हस्तौ मूषकवाहनः ओरो ममावता नित्यं देवस्त्रे पुरघातनः हृदयं मे कुमारो व्याञ्जयन्तः पार्श्वयुग्मकं प्रद्युम्नो मेवताद् पृष्ठं नाभिं शङ्करनन्दनः कटिं नन्दिगणः पातु शिष्णं वीरेश्वरोऽवतु मेढे मेवतु सौभाग्यो भृङ्गिरीटी च गुह्यकं विराटको वता दूरो जानु मे पुष्पदन्तकः जङ्घे मम विकर्तो व्याद्गुल्फावन्त्यगणोऽवतु पादौ चित्तगणः पातु पादाधो लोहितोऽवतु पादपृष्ठं सुन्दरो व्याद्नूपुराढ्यो वपुर्मम विचारो जठरं पातो भूतानि चोग्ररूपकः शिरसः पादपर्यन्तं वपुः सुप्तगणोऽवतु पादादिमूर्धपर्यन्तं वपुः पातो विनर्तकः विस्मारितमुतु यतस्थानं गणेशस्तत्सदावतु पूर्वे मां ह्रीं करालो व्याग्दाग्रेयो विकरालकः दक्षिणे पातु संहारो नैऋत्येरुर्भैरवः पश्चिमे मा महाकालो वायौ कालाग्निभैरवः उत्तरे मां सितासुव्यादेशान्यामसितात्मकः प्रभाते शतपत्रो व्यासहस्रारस्तु मध्यमे
दन्तमालादिनान्तेव्यान्निशिपात्रं सदावतो कलशो मां निशीथेव्यान्निशान्ते परशुस्तथा सर्वत्र सर्वदा पातो शंखयुग्मं च मद्वपुः। ॐ ॐ राजकुले हहौ रणभगे ह्रीं ह्रीं कुद्योतेवतात् श्रीं श्रीं शत्रुगृहे शशौ जलभगे क्लीं क्लीं वनान्तेवतु ग्लौं ग्लूं ग्लैं ग्लूं सर्त्ववीतिषु महाव्याध्यार्तिषु ग्लौं ग्लौं नित्यं यक्षपिशाच भूतफणिषु ग्लौं गं गणेशोऽवतु। इतीदं कवचं गुह्यं सर्वतन्त्रेषु गोपितं वज्रपञ्जरनामं गणेशस्य महात्मनः अङ्गभूतं मनुमयं सर्वाचारैकसाधनं विनानेन न सिद्धिः स्यात् पूजनस्य जपस्य च तस्मात्तु कवचं पुण्यं पठेद्वा धारयेत् सदा तस्य सिद्धिर्महादेवी करस्था पारलौकिकी यम यम कामयते कामं तम तम प्राप्नोति पाठतः अर्धरात्रे पठे नित्यं सर्वाभीष्टफलं लभेत् इति गुह्यं सुकवचं महागणपतिः प्रियं सर्वसिद्धिमयं दिव्यं गोपयेत् परमेश्वरी। श्रीहरिद्रा गणेश कवचम्। ईश्वर उवाच शृणु वक्ष्यामि कवचं सर्वसिद्धिकरं प्रिये पठित्वा पाठयित्वा च मुच्यते सर्वसङ्कटात् अज्ञात्वा कवचं देवी गणेशस्य मनुं जपेत् सिद्धिर्न जायते तस्य कल्पकोटिशतैरपि। ॐ आमोदश्च शिरः पातो प्रमोदश्च शिखोपरि सम्मोदो भ्रूयुगे पातो भूमध्ये च गणाधिपः गणाक्रीडो नेत्रयुगमनासायां गणनायकः गणक्रीडान्वितः पातो वदने सर्वसिद्धये जिह्वायां सुमुखः पातो ग्रीवायां दुर्मुखः सदा विघ्नेषु हृदये पातो विघ्ननाथश्च वक्षसि गणानां नायकः पातो बाहुयुग्मं सदा मम विघ्नकर्ता च ह्युदरे विघ्नहर्ता च लिङ्गके गजवक्त्रः कटिदेशे एकदन्तो नितम्बके लम्बोदरः सदा पातो गुह्यदेशे ममारुणः व्यालयज्ञोपवीते मां पातु पादयुगे सदा जापकः सर्वदा पातो जानुजङ्घे गणाधिपः हारिद्रः सर्वदा पातो सर्वाङ्गे गणनायकः य इदं प्रपठे नित्यं गणेशस्य महेश्वरी कवचं सर्वसिद्धाख्यं सर्वविघ्नविनाशनं सर्वसिद्धिकरं साक्षात् सर्वपापविमोचनं सर्वसम्पदप्रदं साक्षात् सर्वदुःखविमोक्षणं सर्वापत्तिप्रशमनं सर्वशत्रुक्षयङ्करं गृहपीडाज्वरारोगा ये चान्ये गुह्यकादयः पठनाद्धारणादेव नाशमायन्ति तत्क्षणात् धनधान्यकरं देवी कवचं सुरपूजितं समं नास्ति महेशानि त्रैलोक्ये कवचस्य च हारिद्रस्य महादेवी विघ्नराजस्य भूतले किमन्यैर्सदालापैर्यत्रायुर्व्ययतामियात् सुवर्णवर्णसुन्दरं सितैकदन्तबन्धुरं गृहीतपाशकाङ्कुशं वरप्रदाभयप्रदं चतुर्भुजं त्रिलोचनं भुजङ्गमोपवीनितं प्रफुल्लवारिजासनं भजामि सिन्धुराननं किरीटहारकुण्डलं प्रदीप्तबाहुभूषणं प्रचण्डरत्नकङ्कणं प्रशोभिताङ्ग्रियष्टिकं प्रभातसूर्यसुन्दराम्बरद्वयप्रधारिणं सरलहेमनोपुरं प्रशोभिताङ्ग्रिपङ्कजं सुवर्णदण्डमण्डित प्रचण्डचारुचामरं गृहप्रतीर्णसुन्दरं युगक्षणं प्रमोदितं कवीन्द्रचित्तरञ्जकं महाविपत्तिभञ्जकं षडक्षरस्वरूपिणं भजेद् गजेन्द्ररूपिणं विरिञ्चि विष्णुवन्दितं विरूपलोचनस्तुतिं गिरीशदर्शनेच्छया समर्पितं पराशया निरन्तरं सुरासुरः सुपुत्रवामलोचनः महामखेष्टमिष्टकर्मसु भजामि तुन्दिलं मदोघलुब्धचञ्चलार्कमञ्जुगुञ्जितारवं प्रबुद्धचित्तरञ्जकं प्रमोदकर्णचालकम् अनन्यभक्तिमानवं प्रचण्डमुक्तिदायकं नमामि नित्यमादरेण
वक्रतुण्डनायकं दारिद्र्यविद्रावणमाशुकामदं स्तोत्रं पठेदेतदजस्रमादरात् पुत्रे कलत्र स्वजनेषु मैत्री पुमान्मवेदेकवर प्रसादा। श्रीवरद गणेश कवचं श्रीभैरव उवाच महादेवी गणेशस्य वरदस्य महात्मनः कवचं ते प्रवक्ष्यामि वज्रपञ्जरकाभिधम् ओम अस्य श्री महागणपति वज्रपञ्जर कवचस्य श्रीभैरव ऋषिः गायत्र्यं छन्दः श्री महागणपतिर्देवता गङ्बीजं ह्रीं शक्तिः कुरु कुरु कीलकं वज्र विद्या सिद्ध्यर्थे महागणपति वज्रपञ्जर कवच पाठे विनियोगः विघ्नेशं विश्ववन्द्यं सुविपुलयशसं लोकरक्षा प्रदक्षं साक्षात् सर्वापदासु प्रशमन सुमतिं पार्वती प्राणसूनुं प्रायः सर्वासुरेन्द्रैः ससुरमुनिगणैः साधकैः पूज्यमानं कारुण्येनान्तरायामितमभशमनं विघ्नराजं नमामि। ओम श्रीं ह्रीं गं शिरः पातु महागणपतिः प्रभुः विनायको ललाटं मे विघ्नराजो भ्रुवौ मम पातु नेत्रे गणाध्यक्षो नासिकां मे गजाननः श्रुतिमेव तु हेरम्बो गण्डो मोदकशासनः द्वयमातरो मुखं पातु चाधरो पात्वरिन्दनं दन्तान् ममैकदन्तो व्याद्वक्रतुण्डो वताद्रसां गाङ्गेयो मे गलं पातु स्कन्धौ सिंहासनोऽवतु विघ्नान्तको भुजौ पातु हस्तौ मूषकवाहनः ओरो ममावता नित्यं देवस्त्रे पुरघातनः हृदयं मे कुमारो व्याञ्जयन्तः पार्श्वयुग्मकं प्रद्युम्नो मेवताद् पृष्ठं नाभिं शङ्करनन्दनः कटिं नन्दिगणः पातु शिष्णं वीरेश्वरोऽवतु मेढे मेवतु सौभाग्यो भृङ्गिरीटी च गुह्यकं विराटको वता दूरो जानु मे पुष्पदन्तकः जङ्घे मम विकर्तो व्याद्गुल्फावन्त्यगणोऽवतु पादौ चित्तगणः पातु पादाधो लोहितोऽवतु पादपृष्ठं सुन्दरो व्याद्नूपुराढ्यो वपुर्मम विचारो जठरं पातो भूतानि चोग्ररूपकः शिरसः पादपर्यन्तं वपुः सुप्तगणोऽवतु पादादिमूर्धपर्यन्तं वपुः पातु विनर्तकः विस्मारितमुतु यतस्थानं गणेशस्तत्सदावतु पूर्वे मां ह्रीं करालो व्याग्दाग्रेयो विकरालकः दक्षिणे पातु संहारो नैऋत्येरुर्भैरवः पश्चिमे मां महाकालो वायौ कालाग्निभैरवः उत्तरे मां सितासुव्यादेशान्यामसितात्मकः प्रभाते शतपत्रो व्यासहस्रारस्तु मध्यमे दन्तमालादिनान्ते व्यान्निशिपात्रं सदावतु कलशो मां निशीथे व्यान्निशान्ते परशुस्तथा सर्वत्र सर्वदा पातु शङ्खयुग्मं च मद्वपुः ॐ ॐ राजकुले हहौ रणभये ह्रीं ह्रीं कुद्योतेवतात् श्रीं श्रीं शत्रुगृहे शशौ जलभये क्लीं क्लीं वनान्तेवतु ग्लौं ग्लूं ग्लैं ग्लूं सर्त्ववीतिषु महाव्याध्यार्तिषु ग्लौं ग्लौं नित्यं यक्षपिशाचभूतफणिषु ग्लौं गं गणेशोऽवतु इतीदं कवचं गुह्यं सर्वतन्त्रेषु गोपितं वज्रपञ्जरनामं गणेशस्य महात्मनः अंगभूतं मनुमयं सर्वाचारैकसाधनं विनानेन न सिद्धिः स्यात् पूजनस्य जपस्य च तस्मात्तु कवचं पुण्यं पठेद्वा धारयेत् सदा तस्य सिद्धिर्महादेवी करस्था पारलौकिकी यम यम कामयते कामं तम तम प्राप्नोति पाठतः अर्धरात्रे पठे नित्यं सर्वाभीष्टफलं लभेत् इति गुह्यं सुकवचं महागणपतिः प्रियं सर्वसिद्धिमयं दिव्यं गोपयेत् परमेश्वरी। श्रीहरिद्रा गणेश कवचम् ईश्वर उवाच शृणु वक्ष्यामि कवचं सर्वसिद्धिकरं प्रिये पठित्वा पाठयित्वा च मुच्यते सर्वसङ्कटात् अज्ञात्वा कवचं देवी गणेशस्य मनुं जपेत् सिद्धिर्न जायते तस्य कल्पकोटिशतैरपि ओम आमोदश्च शिरः पातो प्रमोदश्च शिखोपरि सम्मोदो भ्रूयुगे पातो भूमध्ये च गणाधिपः गणाक्रीडो नेत्रयुगमनासायां गणनायकः गणक्रीडान्वितः पातो वदने सर्वसिद्धये जिह्वायां सुमुखः पातो ग्रीवायां दुर्मुखः सदा विघ्नेषु हृदये पातो विघ्ननाथश्च वक्षसि गणानां नायकः पातो बाहुयुग्मं सदा मम
विघ्नकर्ता च ह्युदरे विघ्नहर्ता च लिङ्गके गजवक्त्रः कटिदेशे एकदन्तो नितम्बके लम्बोदरः सदा पातु गुह्यदेशे ममारुणः व्यालयज्ञोपवीते मां पातु पादयुगे सदा जापकः सर्वदा पातु जानुजङ्घे गणाधिपः हारिद्रः सर्वदा पातु सर्वाङ्गे गणनायकः य इदं प्रपठे नित्यं गणेशस्य महेश्वरी कवचं सर्वसिद्धाख्यं सर्वविघ्नविनाशनं सर्वसिद्धिकरं साक्षात् सर्वपापविमोचनं सर्वसम्पदप्रदं साक्षात् सर्वदुःखविमोक्षणं सर्वापत्तिप्रशमनं सर्वशत्रुक्षयङ्करं गृहपीडाज्वरारोगा ये चान्ये गुह्यकादयः पठनाद्धारणादेव नाशमायन्ति तत्क्षणात् धनधान्यकरं देवी कवचं सुरपूजितं समं नास्ति महेशानि त्रैलोक्ये कवचस्य च हारिद्रस्य महादेवी विघ्नराजस्य भूतले किमन्यैर्सदालापैर्यत्रायुर्व्ययतामियात् सुवर्णवर्णसुन्दरं सितैकदन्तबन्धुरं गृहीतपाशकाङ्कुशं वरप्रदाभयप्रदं चतुर्भुजं त्रिलोचनं भुजङ्गमोपवीनितं प्रफुल्लवारिजासनं भजामि सिन्धुराननं किरीटहारकुण्डलं प्रदीप्तबाहुभूषणं प्रचण्डरत्नकङ्कणं प्रशोभिताङ्घ्रियष्टिकं प्रभातसूर्यसुन्दराम्बरद्वयप्रधारिणं सरलहेमनोपुरं प्रशोभिताङ्घ्रिपङ्कजं सुवर्णदण्डमण्डित प्रचण्डचारुचामरं गृहप्रतीर्णसुन्दरं युगक्षणं प्रमोदितं कवीन्द्रचित्तरञ्जकं महाविपत्तिभञ्जकं षडक्षरस्वरूपिणं भजेद्गजेन्द्ररूपिणं विरिञ्चि विष्णुवन्दितं विरूपलोचनस्तुतिं गिरीशदर्शनेच्छया समर्पितं पराशया निरन्तरं सुरासुरः सुपुत्रवामलोचनः महामखेष्टमिष्टकर्मसु भजामि तुन्दिलं मदोघलुब्धचञ्चलार्कमञ्जुगुञ्जितारवं प्रबुद्धचित्तरञ्जकं प्रमोदकर्णचालकम् अनन्यभक्तिमानवं प्रचण्डमुक्तिदायकं नमामि नित्यमादरेण वक्रतुण्डनायकं दारिद्र्यविद्रावणमाशुकामदं स्तोत्रं पठेदे तदजस्रमादरात् पुत्रे कलत्रस्वजनेषु मैत्री पुमान्मवेदे कवरप्रसादा श्रीवरदगणेशकवचं श्रीभैरव उवाच महादेवी गणेशस्य वरदस्य महात्मनः कवचं ते प्रवक्ष्यामि वज्रपञ्जरकाभिधम् ॐ अस्य श्रीमहागणपतिवज्रपञ्जरकवचस्य श्रीभैरवऋषिः गायत्र्यं छन्दः श्रीमहागणपतिर्देवता गङ्बीजं ह्रीं शक्तिः कुरु कुरु कीलकं वज्रविद्यासिद्ध्यर्थे महागणपतिवज्रपञ्जरकवचपाठे विनियोगः विघ्नेशं विश्ववन्द्यं सुविपुलयशसं लोकरक्षाप्रदक्षं साक्षात् सर्वापदासु प्रशमनसुमतिं पार्वती प्राणसूनुं प्रायः सर्वासुरेन्द्रैः ससुरमुनिगणैः साधकैः पूज्यमानं कारुण्येनान्तरायामितमभशमनं विघ्नराजं नमामि। ॐ श्रीं ह्रीं गं शिरः पातु महागणपतिः प्रभुः विनायको ललाटं मे विघ्नराजो भ्रुवौ मम पातु नेत्रे गणाध्यक्षो नासिकां मे गजाननः श्रुतिमेव तु हेरम्बो गण्डो मोदकशासनः द्वयमातरो मुखं पातु चाधरो पात्वरिन्दनं दन्तान् ममैकदन्तो व्याद्वक्रतुण्डो वताद्रसां गाङ्गेयो मे गलं पातु स्कन्धौ सिंहासनोऽवतु विघ्नान्तको भुजौ पातु हस्तौ मूषकवाहनः
ओरो ममावता नित्यं देवस्त्रे पुरघातनः हृदयं मे कुमारो व्याञ्जयन्तः पार्श्वयुग्मकम् प्रद्युम्नो मेवतात् पृष्ठं नाभिं शङ्करनन्दनः कटिं नन्दिगणः पातु शिष्णं वीरेश्वरोऽवतु मेढे मेवतु सौभाग्यो भृङ्गिरीटी च गुह्यकम् विराटको वता दूरो जानु मे पुष्पदन्तकः जंघे मम विकर्तो व्याद्गुल्फावन्त्य गणोवतु पादौ चित्तगणः पातु पादाधो लोहितोवतु पादपृष्ठं सुन्दरो व्याद्नूपुराढ्यो वपुर्मम विचारो जठरं पातो भूतानि चोग्ररूपकः शिरसः पादपर्यन्तं वपुः सुप्तगणोवतु पादादिमूर्धपर्यन्तं वपुः पातो विनर्तकः विस्मारितमुतु यतस्थानं गणेशस्तत्सदावतु पूर्वे मां ह्रीं करालो व्याग्दाग्रेयो विकरालकः दक्षिणे पातु संहारो नैऋत्येरुर्भैरवः पश्चिमे मां महाकालो वायौ कालाग्निभैरवः उत्तरे मां सितासुव्यादेशान्यामसितात्मकः प्रभाते शतपत्रो व्यासहस्रारस्तु मध्यमे दन्तमालादिनान्ते व्यान्निशिपात्रं सदावतु कलशो मां निशीथे व्यान्निशान्ते परशुस्तथा सर्वत्र सर्वदा पातु शंखयुग्मं च मद्वपुः ॐ ॐ राजकुले हहौ रणभये ह्रीं ह्रीं कुद्योतेवतात् श्रीं श्रीं शत्रुगृहे शशौ जलभये क्लीं क्लीं वनान्तेवतु ग्लौं ग्लूं ग्लैं ग्लूं सर्त्ववीतिषु महाव्याध्यार्थिषु ग्लौं ग्लौं नित्यं यक्षपिशाच भूतफणिषु ग्लौं गं गणेशोऽवतु इतीदं कवचं गुह्यं सर्वतन्त्रेषु गोपितं वज्रपञ्जरनामं गणेशस्य महात्मनः अंगभूतं मनुमयं सर्वाचारेकसाधनं विनानेन न सिद्धिः स्यात् पूजनस्य जपस्य च तस्मात्तु कवचं पुण्यं पठेद्वा धारयेत् सदा तस्य सिद्धिर्महादेवी करस्था पारलौकिकी यम यम कामयते कामं तम तम प्राप्नोति पाठतः अर्धरात्रे पठे नित्यं सर्वाभीष्टफलं लभेत् इति गुह्यं सुकवचं महागणपतिः प्रियं सर्वसिद्धिमयं दिव्यं गोपयेत् परमेश्वरी श्रीहरिद्रा गणेश कवचम् ईश्वर उवाच शृणु वक्ष्यामि कवचं सर्वसिद्धिकरं प्रिये पठित्वा पाठयित्वा च मुच्यते सर्वसङ्कटात् अज्ञात्वा कवचं देवी गणेशस्य मनुं जपेत् सिद्धिर्न जायते तस्य कल्पकोटिशतैरपि ॐ आमोदश्च शिरः पातु प्रमोदश्च शिखोपरि सम्मोदो भ्रूयुगे पातु भूमध्ये च गणाधिपः गणाक्रीडो नेत्रयुगमनासायां गणनायकः गणक्रीडान्वितः पातु वदने सर्वसिद्धये जिह्वायां सुमुखः पातु ग्रीवायां दुर्मुखः सदा विघ्नेषु हृदये पातु विघ्ननाथश्च वक्षसि गणानां नायकः पातु बाहुयुग्मं सदा मम विघ्नकर्ता च ह्युदरे विघ्नहर्ता च लिङ्गके गजवक्त्रः कटिदेशे एकदन्तो नितम्बके लम्बोदरः सदा पातु गुह्यदेशे ममारुणः व्यालयज्ञोपवीति मां पातु पादयुगे सदा जापकः सर्वदा पातु जानुजङ्घे गणाधिपः हारिद्रः सर्वदा पातु सर्वाङ्गे गणनायकः य इदं प्रपठे नित्यं गणेशस्य महेश्वरी कवचं सर्वसिद्धाख्यं सर्वविघ्नविनाशनं सर्वसिद्धिकरं साक्षात् सर्वपापविमोचनं सर्वसम्पदप्रदं साक्षात् सर्वदुःखविमोक्षणं सर्वापत्तिप्रशमनं सर्वशत्रुक्षयङ्करं गृहपीडाज्वरारोगा ये चान्ये गुह्यकादयः पठनाद्धारणादेव नाशमायन्ति तत्क्षणात् धनधान्यकरं देवी कवचं सुरपूजितं समं नास्ति महेशानि त्रैलोक्ये कवचस्य च हारिद्रस्य महादेवी विघ्नराजस्य भूतले किमन्यैर्सदालापैर्यत्रायुर्व्ययतामिया सुवर्णवर्णसुन्दरं सितैकदन्तबन्धुरं गृहीतपाशकाङ्कुशं वरप्रदाभयप्रदं चतुर्भुजं त्रिलोचनं भुजङ्गमोपवीनितं प्रफुल्लवारिजासनं भजामि सिन्धुराननं किरीटहारकुण्डलं प्रदीप्तबाहुभूषणं प्रचण्डरत्नकङ्कणं प्रशोभिताङ्घ्रियष्टिकं प्रभातसूर्यसुन्दराम्बरद्वयप्रधारिणं सरलहेमनूपुरं
प्रशोभिताङ्घ्रिपङ्कजं सुवर्णदण्डमण्डित प्रचण्डचारुचामरं गृहप्रतीर्णसुन्दरं युगक्षणं प्रमोदितं कवीन्द्रचित्तरञ्जकं महाविपत्तिभञ्जकं षडक्षरस्वरूपिणं भजेद्गजेन्द्ररूपिणं विरिञ्चि विष्णुवन्दितं विरूपलोचनस्तुतिं गिरीशदर्शनेच्छया समर्पितं पराशया निरन्तरं सुरासुरैः सुपुत्रवामलोचनैः महामखेष्टमिष्टकर्मसु भजामि तुन्दिलं मदोघलुब्धचञ्चलार्कमञ्जुगुञ्जितारवं प्रबुद्धचित्तरञ्जकं प्रमोदकर्णचालकम् अनन्यभक्तिमानवं प्रचण्डमुक्तिदायकं नमामि नित्यमादरेण वक्रतुण्डनायकं दारिद्र्यविद्रावणमाशुकामदं स्तोत्रं पठेदेतदजस्रमादरात् पुत्रे कलत्रस्वजनेषु मैत्री पुमान्मवेदेकवरप्रसादा श्रीवरदगणेशकवचं श्रीभैरव उवाच महादेवी गणेशस्य वरदस्य महात्मनः कवचं ते प्रवक्ष्यामि वज्रपञ्जरकाभिधम् ॐ अस्य श्रीमहागणपतिवज्रपञ्जरकवचस्य श्रीभैरवऋषिः गायत्र्यं छन्दः श्रीमहागणपतिर्देवता गङ्बीजं ह्रीं शक्तिः कुरु कुरु कीलकं वज्रविद्यासिद्ध्यर्थे महागणपतिवज्रपञ्जरकवचपाठे विनियोगः विघ्नेशं विश्ववन्द्यं सुविपुलयशसं लोकरक्षाप्रदक्षं साक्षात् सर्वापदासु प्रशमनसुमतिं पार्वती प्राणसूनुं प्रायः सर्वासुरेन्द्रैः ससुरमुनिगणैः साधकैः पूज्यमानं कारुण्येनान्तरायामितमभशमनं विघ्नराजं नमामि। ॐ श्रीं ह्रीं गं शिरः पातु महागणपतिः प्रभुः विनायको ललाटं मे विघ्नराजो भ्रुवौ मम पातु नेत्रे गणाध्यक्षो नासिकां मे गजाननः श्रुतिमेव तु हेरम्बो गण्डो मोदकशासनः द्वे मातरो मुखं पातु चाधरो पात्वरिन्दनं दन्तान् ममैकदन्तो व्याद्वक्रतुण्डो वताद्रसां गाङ्गेयो मे गलं पातु स्कन्धौ सिंहासनोऽवतु विघ्नान्तको भुजौ पातु हस्तौ मूषकवाहनः ओरो ममावता नित्यं देवस्त्रे पुरघातनः हृदयं मे कुमारो व्याञ्जयन्तः पार्श्वयुग्मकं प्रद्युम्नो मेवतात् पृष्ठं नाभिं शङ्करनन्दनः कटिं नन्दिगणः पातु शिष्णं वीरेश्वरोऽवतु मेढे मेवतु सौभाग्यो भृङ्गिरीटी च गुह्यकं विराटको वता दूरो जानु मे पुष्पदन्तकः जङ्घे मम विकर्तो व्याद्गुल्फावन्त्यगणोऽवतु पादौ चित्तगणः पातु पादाधो लोहितोऽवतु पादपृष्ठं सुन्दरो व्याद्नूपुराढ्यो वपुर्मम विचारो जठरं पातो भूतानि चोग्ररूपकः शिरसः पादपर्यन्तं वपुः सुप्तगणोऽवतु पादादिमूर्धपर्यन्तं वपुः पातो विनर्तकः विस्मारितमुतु यतस्थानं गणेशस्तत्सदावतु पूर्वे मां ह्रीं करालो व्याग्दाग्रेयो विकरालकः दक्षिणे पातु संहारो नैऋत्येरुर्भैरवः पश्चिमे मां महाकालो वायौ कालाग्निभैरवः उत्तरे मां सितासुव्यादेशान्यामसितात्मकः प्रभाते शतपत्रो व्यासहस्रारस्तु मध्यमे दन्तमालादिनान्ते व्यान्निशिपात्रं सदावतु कलशो मां निशीथे व्यान्निशान्ते परशुस्तथा सर्वत्र सर्वदा पातु शङ्खयुग्मं च मद्वपुः ॐ ॐ राजकुले हहौ रणभये ह्रीं ह्रीं कुद्योतेवतात् श्रीं श्रीं शत्रुगृहे शशौ जलभये क्लीं क्लीं वनान्तेवतु ग्लौं ग्लूं ग्लैं ग्लूं सर्त्ववीतिषु महाव्याध्यार्थिषु ग्लौं ग्लौं नित्यं यक्षपिशाचभूतफणिषु ग्लौं गं गणेशोऽवतु इतीदं कवचं गुह्यं सर्वतन्त्रेषु गोपितं वज्रपञ्जरनामं गणेशस्य महात्मनः
अंगभूतं मनोमयं सर्वाचारेक साधनं विनानेन न सिद्धिः स्यात् पूजनस्य जपस्य च तस्मात्तु कवचं पुण्यं पठेद्वा धारयेत् सदा तस्य सिद्धिर्महादेवी करस्था पारलौकिकी यम यम कामयते कामं तम तम प्राप्नोति पाठतः अर्धरात्रे पठे नित्यं सर्वाभीष्टफलं लभेत् इति गुह्यं सुकवचं महागणपतिः प्रियं सर्वसिद्धिमयं दिव्यं गोपयेत् परमेश्वरी। श्रीहरिद्रा गणेश कवचम्। ईश्वर उवाच शृणु वक्ष्यामि कवचं सर्वसिद्धिकरं प्रिये पठित्वा पाठयित्वा च मुच्यते सर्वसङ्कटात् अज्ञात्वा कवचं देवी गणेशस्य मनुं जपेत् सिद्धिर्न जायते तस्य कल्पकोटिशतैरपि। ओम आमोदश्च शिरः पातो प्रमोदश्च शिखोपरि सम्मोदो भ्रूयुगे पातो भूमध्ये च गणाधिपः गणाक्रीडो नेत्रयुगमनासायां गणनायकः गणक्रीडान्वितः पातो वदने सर्वसिद्धये जिह्वायां सुमुखः पातो ग्रीवायां दुर्मुखः सदा विघ्नेषु हृदये पातो विघ्ननाथश्च वक्षसि गणानां नायकः पातो बाहुयुग्मं सदा मम विघ्नकर्ता च ह्युदरे विघ्नहर्ता च लिङ्गके गजवक्त्रः कटिदेशे एकदन्तो नितम्बके लम्बोदरः सदा पातो गुह्यदेशे ममारुणः व्यालयज्ञोपवीते मां पातु पादयुगे सदा जापकः सर्वदा पातो जानुजङ्घे गणाधिपः हारिद्रः सर्वदा पातो सर्वाङ्गे गणनायकः य इदं प्रपठे नित्यं गणेशस्य महेश्वरी कवचं सर्वसिद्धाख्यं सर्वविघ्नविनाशनं सर्वसिद्धिकरं साक्षात् सर्वपापविमोचनं सर्वसम्पदप्रदं साक्षात् सर्वदुःखविमोक्षणं सर्वापत्तिप्रशमनं सर्वशत्रुक्षयङ्करं गृहपीडाज्वरारोगा ये चान्ये गुह्यकादयः पठनाद्धारणादेव नाशमायन्ति तत्क्षणात् धनधान्यकरं देवी कवचं सुरपूजितं समं नास्ति महेशानि त्रैलोक्ये कवचस्य च हारिद्रस्य महादेवी विघ्नराजस्य भूतले किमन्यैर्सदालापैर्यत्रायुर्व्ययतामियात् सुवर्णवर्णसुन्दरं सितैकदन्तबन्धुरं गृहीतपाशकाङ्कुशं वरप्रदाभयप्रदं चतुर्भुजं त्रिलोचनं भुजङ्गमोपवीनितं प्रफुल्लवारिजासनं भजामि सिन्धुराननं किरीटहारकुण्डलं प्रदीप्तबाहुभूषणं प्रचण्डरत्नकङ्कणं प्रशोभिताङ्घ्रियष्टिकं प्रभातसूर्यसुन्दराम्बरद्वयप्रधारिणं सरलहेमनोपुरं प्रशोभिताङ्घ्रिपङ्कजं सुवर्णदण्डमण्डित प्रचण्डचारुचामरं गृहप्रतीर्णसुन्दरं युगक्षणं प्रमोदितं कवीन्द्रचित्तरञ्जकं महाविपत्तिभञ्जकं षडक्षरस्वरूपिणं भजेद्गजेन्द्ररूपिणं विरिञ्चि विष्णुवन्दितं विरूपलोचनस्तुतिं गिरीशदर्शनेच्छया समर्पितं पराशया निरन्तरं सुरासुरैः सुपुत्रवामलोचनैः महामखेष्टमिष्टकर्मसु भजामि तुन्दिलं मदोघलुब्धचञ्चलार्कमञ्जुगुञ्जितारवं प्रबुद्धचित्तरञ्जकं प्रमोदकर्णचालकम् अनन्यभक्तिमानवं प्रचण्डमुक्तिदायकं नमामि नित्यमादरेण वक्रतुण्डनायकं दारिद्र्यविद्रावणमाशुकामदं स्तोत्रं पठेदेतदजस्रमादरात् पुत्रे कलत्रस्वजनेषु मैत्री पुमान्मवेदेकवरप्रसादा। श्रीवरदगणेशकवचं श्रीभैरव उवाच महादेवी गणेशस्य वरदस्य महात्मनः कवचं ते प्रवक्ष्यामि वज्रपञ्जरकाभिधम्। ओम अस्य श्री महागणपति वज्रपञ्जर कवचस्य श्री भैरव ऋषिः गायत्र्यं छन्दः श्री महागणपतिर्देवता गङ्बीजं ह्रीं शक्तिः कुरु कुरु कीलकं
वज्र विद्या सिद्ध्यर्थे महागणपति वज्र पंजर कवच पाठे विनियोगः विघ्नेशं विश्ववन्द्यं सुविपुल यशसं लोकरक्षा प्रदक्षं साक्षात् सर्वापदा सुप्रशमन सुमतिं पार्वती प्राणसूनुं प्रायः सर्वासुरेन्द्रैः ससुरमुनिगणैः साधकैः पूज्यमानं कारुण्येनान्तरायामितमभशमनं विघ्नराजं नमामि। ओम श्रीं ह्रीं गं शिरः पातु महागणपतिः प्रभुः विनायको ललाटं मे विघ्नराजो भ्रुवौ मम पातु नेत्रे गणाध्यक्षो नासिकां मे गजाननः श्रुतिमेव तु हेरम्बो गण्डो मोदकशासनः द्वे मातरो मुखं पातु चाधरो पात्वरिन्दनं दन्तान् ममैकदन्तो व्याद्वक्रतुण्डो वताद्रसां गाङ्गेयो मे गलं पातु स्कन्धौ सिंहासनोऽवतु विघ्नान्तको भुजौ पातु हस्तौ मूषकवाहनः ओरो ममावता नित्यं देवस्त्रे पुरघातनः हृदयं मे कुमारो व्याञ्जयन्तः पार्श्वयुग्मकं प्रद्युम्नो मेऽवतात् पृष्ठं नाभिं शङ्करनन्दनः कटिं नन्दिगणः पातु शिष्णं वीरेश्वरोऽवतु मेढे मेऽवतु सौभाग्यो भृङ्गिरीटी च गुह्यकं विराटको वता दूरो जानु मे पुष्पदन्तकः जंघे मम विकर्तो व्याद्गुल्फावन्त्यगणोऽवतु पादौ चित्तगणः पातु पादाधो लोहितोऽवतु पादपृष्ठं सुन्दरो व्याद्नूपुराढ्यो वपुर्मम विचारो जठरं पातो भूतानि चोग्ररूपकः शिरसः पादपर्यन्तं वपुः सुप्तगणोऽवतु पादादिमूर्धपर्यन्तं वपुः पातो विनर्तकः विस्मारितमुतु यतस्थानं गणेशस्तत्सदावतु पूर्वे मां ह्रीं करालो व्याग्दाग्रेयो विकरालकः दक्षिणे पातु संहारो नैऋत्येरुर्भैरवः पश्चिमे मा महाकालो वायौ कालाग्निभैरवः उत्तरे मां सितासुव्यादेशान्यामसितात्मकः प्रभाते शतपत्रो व्यासहस्रारस्तु मध्यमे दन्तमालादिनान्ते व्यान्निशिपात्रं सदावतु कलशो मां निशीथे व्यान्निशान्ते परशुस्तथा सर्वत्र सर्वदा पातु शंखयुग्मं च मद्वपुः ओम ओम राजकुले हहौ रणभये ह्रीं ह्रीं कुद्योतेवतात् श्रीं श्रीं शत्रुगृहे शशौ जलभये क्लीं क्लीं वनान्तेवतु ग्लौं ग्लूं ग्लैं ग्लूं सर्त्ववीतिषु महाव्याध्यार्तिषु ग्लौं ग्लौं नित्यं यक्षपिशाच भूतफणिषु ग्लौं गं गणेशोऽवतु इतीदं कवचं गुह्यं सर्वतन्त्रेषु गोपितं वज्रपञ्जरनामं गणेशस्य महात्मनः अंगभूतं मनुमयं सर्वाचारैकसाधनं विनानेन न सिद्धिः स्यात् पूजनस्य जपस्य च तस्मात्तु कवचं पुण्यं पठेद्वा धारयेत् सदा तस्य सिद्धिर्महादेवी करस्था पारलौकिकी यम यम कामयते कामं तम तम प्राप्नोति पाठतः अर्धरात्रे पठे नित्यं सर्वाभीष्टफलं लभेत् इति गुह्यं सुकवचं महागणपतिः प्रियं सर्वसिद्धिमयं दिव्यं गोपयेत् परमेश्वरी श्रीहरिद्रा गणेश कवचम् ईश्वर उवाच शृणु वक्ष्यामि कवचं सर्वसिद्धिकरं प्रिये पठित्वा पाठयित्वा च मुच्यते सर्वसङ्कटात् अज्ञात्वा कवचं देवी गणेशस्य मनुं जपेत् सिद्धिर्न जायते तस्य कल्पकोटिशतैरपि ओम आमोदश्च शिरः पातो प्रमोदश्च शिखोपरि सम्मोदो भ्रूयुगे पातो भूमध्ये च गणाधिपः गणाक्रीडो नेत्रयुगमनासायां गणनायकः गणक्रीडान्वितः पातो वदने सर्वसिद्धये जिह्वायां सुमुखः पातो ग्रीवायां दुर्मुखः सदा विघ्नेषु हृदये पातो विघ्ननाथश्च वक्षसि गणानां नायकः पातो बाहुयुग्मं सदा मम विघ्नकर्ता च ह्युदरे विघ्नहर्ता च लिङ्गके गजवक्त्रः कटिदेशे एकदन्तो नितम्बके लम्बोदरः सदा पातो गुह्यदेशे ममारुणः व्यालयज्ञोपवीते मां पातु पादयुगे सदा जापकः सर्वदा पातो जानुजङ्घे गणाधिपः हारिद्रः सर्वदा पातो सर्वाङ्गे गणनायकः य इदं प्रपठे नित्यं गणेशस्य महेश्वरी कवचं सर्वसिद्धाख्यं सर्वविघ्नविनाशनं सर्वसिद्धिकरं साक्षात् सर्वपापविमोचनं सर्वसम्पदप्रदं साक्षात् सर्वदुःखविमोक्षणं सर्वापत्तिप्रशमनं सर्वशत्रुक्षयङ्करं गृहपीडाज्वरारोगा ये चान्ये गुह्यकादयः पठनाद्धारणादेव नाशमायन्ति तत्क्षणात्
धनधान्यकरं देवी कवचं सुरपूजितं समं नास्ति महेशानि त्रैलोक्ये कवचस्य च हारिद्रस्य महादेवी विघ्नराजस्य भूतले किमन्यरसदालापैर्यत्रायुर्व्ययतामियात् सुवर्णवर्ण सुन्दरं सितैकदन्तबन्धुरं गृहीतपाशकाङ्कुशं वरप्रदाभयप्रदं चतुर्भुजं त्रिलोचनं भुजङ्गमोपवीनितं प्रफुल्लवारिजासनं भजामि सिन्धुराननं किरीटहारकुण्डलं प्रदीप्तबाहुभूषणं प्रचण्डरत्नकङ्कणं प्रशोभिताङ्घ्रियष्टिकं प्रभातसूर्यसुन्दराम्बरद्वयप्रधारिणं सरलहेमनोपुरं प्रशोभिताङ्घ्रिपङ्कजं सुवर्णदण्डमण्डित प्रचण्डचारुचामरं गृहप्रतीर्णसुन्दरं युगक्षणं प्रमोदितं कवीन्द्रचित्तरञ्जकं महाविपत्तिभञ्जकं षडक्षरस्वरूपिणं भजेद् गजेन्द्ररूपिणं विरिञ्चि विष्णुवन्दितं विरूपलोचनस्तुतिं गिरीशदर्शनेच्छया समर्पितं पराशया निरन्तरं सुरासुरः सुपुत्रवामलोचनः महामखेष्टमिष्टकर्मसु भजामि तुन्दिलं मदोघलुब्धचञ्चलार्कमञ्जुगुञ्जितारवं प्रबुद्धचित्तरञ्जकं प्रमोदकर्णचालकम् अनन्यभक्तिमानवं प्रचण्डमुक्तिदायकं नमामि नित्यमादरेण वक्रतुण्डनायकं दारिद्र्यविद्रावणमाशुकामदं स्तोत्रं पठेदे तदजस्रमादरात् पुत्रे कलत्रस्वजनेषु मैत्री पुमान्मवेदे कवरप्रसादा श्रीवरदगणेशकवचं श्रीभैरव उवाच महादेवी गणेशस्य वरदस्य महात्मनः कवचं ते प्रवक्ष्यामि वज्रपञ्जरकाभिधम् ॐ अस्य श्रीमहागणपतिवज्रपञ्जरकवचस्य श्रीभैरवऋषिः गायत्र्यं छन्दः श्रीमहागणपतिर्देवता गङ्बीजं ह्रीं शक्तिः कुरु कुरु कीलकं वज्रविद्यासिद्ध्यर्थे महागणपतिवज्रपञ्जरकवचपाठे विनियोगः विघ्नेशं विश्ववन्द्यं सुविपुलयशसं लोकरक्षाप्रदक्षं साक्षात् सर्वापदासु प्रशमनसुमतिं पार्वती प्राणसूनुं प्रायः सर्वासुरेन्द्रैः ससुरमुनिगणैः साधकैः पूज्यमानं कारुण्येनान्तरायामितमभशमनं विघ्नराजं नमामि। ॐ श्रीं ह्रीं गं शिरः पातु महागणपतिः प्रभुः विनायको ललाटं मे विघ्नराजो भ्रुवौ मम पातु नेत्रे गणाध्यक्षो नासिकां मे गजाननः श्रुतिमेव तु हेरम्बो गण्डो मोदकशासनः द्वे मातरो मुखं पातु चाधरो पात्वरिन्दनं दन्तान् ममैकदन्तो व्याद्वक्रतुण्डो वताद्रसां गाङ्गेयो मे गलं पातु स्कन्धौ सिंहासनोऽवतु विघ्नान्तको भुजौ पातु हस्तौ मूषकवाहनः ओरो ममावता नित्यं देवस्त्रे पुरघातनः हृदयं मे कुमारो व्याञ्जयन्तः पार्श्वयुग्मकं प्रद्युम्नो मेवताद् पृष्ठं नाभिं शङ्करनन्दनः कटिं नन्दिगणः पातु शिष्णं वीरेश्वरोऽवतु मेढे मेवतु सौभाग्यो भृङ्गिरीटी च गुह्यकं विराटको वता दूरो जानु मे पुष्पदन्तकः जङ्घे मम विकर्तो व्याद्गुल्फावन्त्यगणोऽवतु पादौ चित्तगणः पातु पादाधो लोहितोऽवतु पादपृष्ठं सुन्दरो व्याद्नूपुराढ्यो वपुर्मम विचारो जठरं पातो भूतानि चोग्ररूपकः शिरसः पादपर्यन्तं वपुः सुप्तगणोऽवतु पादादिमूर्धपर्यन्तं वपुः पातो विनर्तकः विस्मारितमुतु यतस्थानं गणेशस्तत्सदावतु पूर्वे मां ह्रीं करालो व्याग्दाग्रेयो विकरालकः दक्षिणे पातु संहारो नैऋत्येरुर्भैरवः पश्चिमे मा महाकालो
वायौ कालाग्निभैरवः उत्तरे मां सिता सुव्यादेशान्यामसितात्मकः प्रभाते शतपत्रो व्यासहस्रारस्तु मध्यमे दन्तमालादिनान्ते व्यान्निशिपात्रं सदावतो कलशो मां निशीथे व्यान्निशान्ते परशुस्तथा सर्वत्र सर्वदा पातु शंखयुग्मं च मद्वपुः ॐ ॐ राजकुले हहौ रणभये ह्रीं ह्रीं कुद्योतेवतात् श्रीं श्रीं शत्रुगृहे शशौ जलभये क्लीं क्लीं वनान्तेवतु ग्लौं ग्लूं ग्लैं ग्लूं सर्त्ववीतिषु महाव्याध्यार्तिषु ग्लौं ग्लौं नित्यं यक्षपिशाच भूतफणिषु ग्लौं गं गणेशोऽवतु इतीदं कवचं गुह्यं सर्वतन्त्रेषु गोपितं वज्रपञ्जरनामं गणेशस्य महात्मनः अंगभूतं मनुमयं सर्वाचारेकसाधनं विनानेन न सिद्धिः स्यात् पूजनस्य जपस्य च तस्मात्तु कवचं पुण्यं पठेद्वा धारयेत् सदा तस्य सिद्धिर्महादेवी करस्था पारलौकिकी यम यम कामयते कामं तम तम प्राप्नोति पाठतः अर्धरात्रे पठे नित्यं सर्वाभीष्टफलं लभेत् इति गुह्यं सुकवचं महागणपतिः प्रियं सर्वसिद्धिमयं दिव्यं गोपयेत् परमेश्वरी श्रीहरिद्रा गणेश कवचम् ईश्वर उवाच शृणु वक्ष्यामि कवचं सर्वसिद्धिकरं प्रिये पठित्वा पाठयित्वा च मुच्यते सर्वसङ्कटात् अज्ञात्वा कवचं देवी गणेशस्य मनुं जपेत् सिद्धिर्न जायते तस्य कल्पकोटिशतैरपि ॐ आमोदश्च शिरः पातो प्रमोदश्च शिखोपरि सम्मोदो भ्रूयुगे पातो भूमध्ये च गणाधिपः गणाक्रीडो नेत्रयुगमनासायां गणनायकः गणक्रीडान्वितः पातो वदने सर्वसिद्धये जिह्वायां सुमुखः पातो ग्रीवायां दुर्मुखः सदा विघ्नेषु हृदये पातो विघ्ननाथश्च वक्षसि गणानां नायकः पातो बाहुयुग्मं सदा मम विघ्नकर्ता च ह्युदरे विघ्नहर्ता च लिङ्गके गजवक्त्रः कटिदेशे एकदन्तो नितम्बके लम्बोदरः सदा पातो गुह्यदेशे ममारुणः व्यालयज्ञोपवीते मां पातु पादयुगे सदा जापकः सर्वदा पातो जानुजङ्घे गणाधिपः हारिद्रः सर्वदा पातो सर्वाङ्गे गणनायकः य इदं प्रपठे नित्यं गणेशस्य महेश्वरी कवचं सर्वसिद्धाख्यं सर्वविघ्नविनाशनं सर्वसिद्धिकरं साक्षात् सर्वपापविमोचनं सर्वसम्पदप्रदं साक्षात् सर्वदुःखविमोक्षणं सर्वापत्तिप्रशमनं सर्वशत्रुक्षयङ्करं गृहपीडाज्वरारोगा ये चान्ये गुह्यकादयः पठनाद्धारणादेव नाशमायन्ति तत्क्षणात् धनधान्यकरं देवी कवचं सुरपूजितं समं नास्ति महेशानि त्रैलोक्ये कवचस्य च हारिद्रस्य महादेवी विघ्नराजस्य भूतले किमन्यैर्सदालापैर्यत्रायुर्व्ययतामियात् सुवर्णवर्णसुन्दरं सितैकदन्तबन्धुरं गृहीतपाशकाङ्कुशं वरप्रदाभयप्रदं चतुर्भुजं त्रिलोचनं भुजङ्गमोपवीनितं प्रफुल्लवारिजासनं भजामि सिन्धुराननं किरीटहारकुण्डलं प्रदीप्तबाहुभूषणं प्रचण्डरत्नकङ्कणं प्रशोभिताङ्घ्रियष्टिकं प्रभातसूर्यसुन्दराम्बरद्वयप्रधारिणं सरलहेमनोपुरं प्रशोभिताङ्घ्रिपङ्कजं सुवर्णदण्डमण्डित प्रचण्डचारुचामरं गृहप्रतीर्णसुन्दरं युगक्षणं प्रमोदितं कवीन्द्रचित्तरञ्जकं महाविपत्तिभञ्जकं षडक्षरस्वरूपिणं भजेद् गजेन्द्ररूपिणं विरिञ्चि विष्णुवन्दितं विरूपलोचनस्तुतिं गिरीशदर्शनेच्छया समर्पितं पराशया निरन्तरं सुरासुरः सुपुत्रवामलोचनः महामखेष्टमिष्टकर्मसु भजामि तुन्दिलं मदोघलुब्धचञ्चलार्कमञ्जुगुञ्जितारवं प्रबुद्धचित्तरञ्जकं प्रमोदकर्णचालकम् अनन्यभक्तिमानवं प्रचण्डमुक्तिदायकं
मुक्तिदायकं नमामि नित्यमादरेण वक्रतुण्डनायकं दारिद्र्यविद्रावणमाशुकामदं स्तोत्रं पठेदेतदजस्रमादरात् पुत्रे कलत्र स्वजनेषु मैत्री पुमान्मवेदेकवर प्रसादा। श्रीवरद गणेश कवचं श्रीभैरव उवाच महादेवी गणेशस्य वरदस्य महात्मनः कवचं ते प्रवक्ष्यामि वज्रपञ्जरकाभिधम् ओम अस्य श्री महागणपति वज्रपञ्जर कवचस्य श्रीभैरव ऋषिः गायत्र्यं छन्दः श्री महागणपतिर्देवता गङ्बीजं ह्रीं शक्तिः कुरु कुरु कीलकं वज्र विद्या सिद्ध्यर्थे महागणपति वज्रपञ्जर कवच पाठे विनियोगः विघ्नेशं विश्ववन्द्यं सुविपुलयशसं लोकरक्षा प्रदक्षं साक्षात् सर्वापदासु प्रशमन सुमतिं पार्वती प्राणसूनुं प्रायः सर्वासुरेन्द्रैः ससुरमुनिगणैः साधकैः पूज्यमानं कारुण्येनान्तरायामितमभयशमनं विघ्नराजं नमामि। ओम श्रीं ह्रीं गं शिरः पातु महागणपतिः प्रभुः विनायको ललाटं मे विघ्नराजो भ्रुवौ मम पातु नेत्रे गणाध्यक्षो नासिकां मे गजाननः श्रुतिमेव तु हेरम्बो गण्डो मोदकशासनः द्वयमातरो मुखं पातु चाधरो पात्वरिन्दनं दन्तान् ममैकदन्तो व्याद्वक्रतुण्डो वताद्रसां गाङ्गेयो मे गलं पातु स्कन्धौ सिंहासनोऽवतु विघ्नान्तको भुजौ पातु हस्तौ मूषकवाहनः ओरो ममावता नित्यं देवस्त्रे पुरघातनः हृदयं मे कुमारो व्याञ्जयन्तः पार्श्वयुग्मकं प्रद्युम्नो मेवताद् पृष्ठं नाभिं शङ्करनन्दनः कटिं नन्दिगणः पातु शिष्णं वीरेश्वरोऽवतु मेढे मेवतु सौभाग्यो भृङ्गिरीटी च गुह्यकं विराटको वता दूरो जानु मे पुष्पदन्तकः जङ्घे मम विकर्तो व्याद्गुल्फावन्त्यगणोऽवतु पादौ चित्तगणः पातु पादाधो लोहितोऽवतु पादपृष्ठं सुन्दरो व्याद्नूपुराढ्यो वपुर्मम विचारो जठरं पातो भूतानि चोग्ररूपकः शिरसः पादपर्यन्तं वपुः सुप्तगणोऽवतु पादादिमूर्धपर्यन्तं वपुः पातु विनर्तकः विस्मारितमुतु यतस्थानं गणेशस्तत्सदावतु पूर्वे मां ह्रीं करालो व्याग्दाग्रेयो विकरालकः दक्षिणे पातु संहारो नैऋत्येरुर्भैरवः पश्चिमे मां महाकालो वायौ कालाग्निभैरवः उत्तरे मां सितासुव्यादेशान्यामसितात्मकः प्रभाते शतपत्रो व्यासहस्रारस्तु मध्यमे दन्तमालादिनान्ते व्यान्निशिपात्रं सदावतु कलशो मां निशीथे व्यान्निशान्ते परशुस्तथा सर्वत्र सर्वदा पातु शङ्खयुग्मं च मद्वपुः ॐ ॐ राजकुले हहौ रणभये ह्रीं ह्रीं कुद्योतेवतात् श्रीं श्रीं शत्रुगृहे शशौ जलभये क्लीं क्लीं वनान्तेवतु ग्लौं ग्लूं ग्लैं ग्लूं सर्त्ववीतिषु महाव्याध्यार्तिषु ग्लौं ग्लौं नित्यं यक्षपिशाचभूतफणिषु ग्लौं गं गणेशोऽवतु इतीदं कवचं गुह्यं सर्वतन्त्रेषु गोपितं वज्रपञ्जरनामं गणेशस्य महात्मनः अंगभूतं मनुमयं सर्वाचारैकसाधनं विनानेन न सिद्धिः स्यात् पूजनस्य जपस्य च तस्मात्तु कवचं पुण्यं पठेद्वा धारयेत् सदा तस्य सिद्धिर्महादेवी करस्था पारलौकिकी यम यम कामयते कामं तम तम प्राप्नोति पाठतः अर्धरात्रे पठे नित्यं सर्वाभीष्टफलं लभेत् इति गुह्यं सुकवचं महागणपतिः प्रियं सर्वसिद्धिमयं दिव्यं गोपयेत् परमेश्वरी। श्रीहरिद्रा गणेश कवचम् ईश्वर उवाच शृणु वक्ष्यामि कवचं सर्वसिद्धिकरं प्रिये पठित्वा पाठयित्वा च मुच्यते सर्वसङ्कटात् अज्ञात्वा कवचं देवी गणेशस्य मनुं जपेत् सिद्धिर्न जायते तस्य कल्पकोटिशतैरपि ओम आमोदश्च शिरः पातो प्रमोदश्च शिखोपरि सम्मोदो भ्रूयुगे पातो भूमध्ये च गणाधिपः गणाक्रीडो नेत्रयुगमनासायां गणनायकः गणक्रीडान्वितः पातो वदने सर्वसिद्धये जिह्वायां सुमुखः पातो ग्रीवायां दुर्मुखः सदा
विघ्नेषु हृदये पातो विघ्ननाथश्च वक्षसि गणानां नायकः पातो बाहुयुग्मं सदा मम विघ्नकर्ता च ह्युदरे विघ्नहर्ता च लिङ्गके गजवक्त्रः कटिदेशे एकदन्तो नितम्बके लम्बोदरः सदा पातो गुह्यदेशे ममारुणः व्यालयज्ञोपवीते मां पातु पादयुगे सदा जापकः सर्वदा पातो जानुजङ्घे गणाधिपः हारिद्रः सर्वदा पातो सर्वाङ्गे गणनायकः य इदं प्रपठे नित्यं गणेशस्य महेश्वरी कवचं सर्वसिद्धाख्यं सर्वविघ्नविनाशनं सर्वसिद्धिकरं साक्षात् सर्वपापविमोचनं सर्वसम्पदप्रदं साक्षात् सर्वदुःखविमोक्षणं सर्वापत्तिप्रशमनं सर्वशत्रुक्षयङ्करं गृहपीडाज्वरारोगा ये चान्ये गुह्यकादयः पठनाद्धारणादेव नाशमायन्ति तत्क्षणात् धनधान्यकरं देवी कवचं सुरपूजितं समं नास्ति महेशानि त्रैलोक्ये कवचस्य च हारिद्रस्य महादेवी विघ्नराजस्य भूतले किमन्यैर्सदा लापैर्यत्रायुर्व्ययतामियात्।